ओम श्री दुर्गा देव्यै नमः। श्री दुर्गाष्टोत्तर सतनाम स्तोत्रम ईश्वरवा सतनाम प्रवक्ष्यामि। श्री कमलानि यश प्रसाद मात्रेण दुर्गा प्रीता भविष्यति। ओम सती साध्वी भव प्रीता भावनी भव मोचनी आर्या दुर्गा जय त्रिनेत्रा सुधारिणी वीणाग्रहाणी चित्रा चंद्रघंटा महात्मा मनोबुद्धिरहंकार चित्तरूपा जिताति सर्वमंत्रमयी सत्या सत्यानंद अनंता भावनी भाव्या भव्य हस्तागति श्याम भविदे माता च चिंतारत्न्या सर्वविद्या दक्षकन्या दक्ष विनाशिनी अर्पणार्णीकरण च पाटला पाटलावती पाटंबरी परिधान कमलजी रंजनी अमे विक्रमा कुरा सुंदरी सुरसुंदरी बंदुर्गा च मातंगी मातंगिसा ब्राह्मी माहेश्वरी चैंद्री कौमारी वैष्णिता चामुंडा चै बाराही लक्ष्मी सा प्रसागति विनोद कर्षिणी ज्ञाना च क्रिया नित्याय बुद्धिता बहुला बहुल प्रेम सर्ववाहन वाहन शुंभ शुंभ महिषासुरमर्दिनी मधुकैटवंचन सर्व मंत्रिणी च चामुंड विनाशिनी सर्वासुरविनाशिनी च सर्वदानधातिनी सर्वशास्त्रमयी सत्या सर्वास्त्रधारिणी तथा अनेकास्त्रहस्ता अनेकास्त्रधारिणी कुमारी चैकन्या च कैसरुक्ति अपौढ़ा च पाठमाता फलप्रदा महोदरी मुक्तकेशी घोरूपा महाबला अग्निज्वाला काला नारायणी भद्रकाली विष्णुराजपुरी शिवदूते काली च अनंता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षमा परमादि यो इदं प्रभृति दुर्गानां ताष्टकं नाशाध्यं भीतिरिषु लोकेषु पार्वती धनं धान्यं संजायं सन्तिनि च चातुर्शास्त्रीं कुमारी पूज्येता तु ध्याता देवी सुरेश्वरी पूज्येत पर्या भक्ता पठेन्नाम ताष्टकं तस्सीद्भर्वे देवी सर्वेषु वेषु राजनोदास्तां यान्ति यासु गौरोचनाल्कुसिन्दूर कपूर मधुत्रेण विलिख्य यन्त्र विधिना विदिगु भवेस्ता सार्जिस्वा भावास्यानि सामग्री चन्द्रे सद्विसाङ्क्ते विलिख्य प्रभेदस्तोत्र स भवेत् संपदाम् इति विश्व शास्त्री दुर्गा स्तोत्र सतनाम पूर्ण हुआ। ये शंकर जी पार्वती जी से कहते हैं, कमला ने जब मैं अष्टोत्तर सतनाम का वर्णन करता हूँ सुनो, जिसके प्रसाद से पाठ या श्रवण मात्र से परम साध्वी भगवती दुर्गा प्रसन्न हो गई। ओम सती ओम सात्वी ओम भावप्रीता भगवान शिव पर प्रीति रखने वाली भवानी भवमोचनी संसार बंधन से मुक्त करने वाली। इसमें भगवान माँ दुर्गा का 108 नाम है। अगर आपसे समय ना मिले तो यही 108 नाम का ही अष्टोत्तर का जाप कर लें, इससे आपको बहुत ही लाभ मिलेगा, भयंकर लाभ मिलेगा, इसका आप अनुमान नहीं लगा सकते। 108 दुर्गा देवी का इसमें पाठ का वर्णन किया हुआ है।